अयि देव पुरा किल त्वयि स्तनन्दये परिजृम्बणतो व्यपावृते वदने विश्वमचष्टवल्लवी पुनरप्यथ बालकैः समम् लीला निरते जगत्पते फलसञ्चयवञ्चनकृदा तव मृद्भोजनमूचुरर्भकाः अयिते प्रलयावदौ विभो क्षितितोयादिसमस्तभक्षिणः मृदुपाशनतोरुजा भवेदिति भीता जननी जननीचुकोपसायि दुर्विनयात्मकत्वया किमु मृत्सा बतवत्स भक्षिता इति मातृगिरं चिरं विभो त्वं प्रति जग्निषे हसन् अयिते सकलैर्विनिश्चिते विमतिश्चेद्वदनम् विदार्यताम् इति मातृविभत्सितो मुखम् विकसत् पद्मनिभं व्यदारयः अपि मृल्लवदर्शनोत्सुकाम् जननीम् ताम् बहु तर्पयन्निव पृथिवीम् निखिलाम् न केवलम् भुवनानि अप्यखिलान्यदीदृशः कुहचिद्वनमम्बुदे क्वचित् क्वचिदब्रम् कुहचिद्रसातलम् मनुजादनुजाः क्वचित् सुराः ददृशे किन्न तदा त्वदानने कलशाम्बुदिशायिनम् पुनः पर स्वपुरश्च निजार्बकात्मकम् कतिधा त्वाम् न विकसद्भुवने मुखोदरे ननु भूयोऽपि तता विधाननः अनया स्फुटमीक्षितो भवान् अनवस्थाम् जगताम् बता तनोत् द्रुततत्त्वधियम् तदा क्षणम् जननीम् प्रणये न मोहयन् स्तनमम् बदिशेति उपासजन् भगवन् अद्भुतबाल पाहि Narayana, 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 narayana,